सोमानंदपादैः। तो प्रथमे आनिके प्रथम कारिकायां लिखति यत् अस्मद्रूपसमाविष्टः स्वात्मनात्मनिवारणे शिवः करोतु निजया नमः शक्त्या ततात्मने। अस्मिन् स्वात्मनात्मनिवारणे नाम स्वयं स्वसद्भावं ज्ञापयित्वा शिवः स्वसद्भाव स्वात्माभेदेन शिवत्वाभ्युपगति प्रत्यूहान् अपि निस्सारयति। अस्य कृते पृथक् कस्यचित् न अपेक्षते। अस्मद्रूपसमाविष्टः योऽहं नमस्करोमि स शिवो अस्मद्रूपेण ऐक्यं प्राप्तः। वस्तुस्थित्या हि सर्वतत्त्वविग्रहो वक्ष्यमाणनीत्या शिवः। अत्र सर्वतत्त्वविग्रह नाम षट्त्रिंशत् तत्त्वानां उल्लेखः। यदि शिवः अनुत्तरः तर्हि तु षट्त्रिंशत् तत्त्वानाम् तत्र प्रसङ्गः। यदि शिवः षट्त्रिंशत् तत्त्वान्तरवर्ती शिवः अर्थात प्रथमस्तत्त्वम् अकारः अकारवाच्यः सः पंचत्रिंशत्सु अवशिष्टेषु तत्त्वेषु तस्य स विग्रह उक्तं शिवदृष्टादौ तस्य किं नाम दृश्यं शरीरम् एकं सूत्रं वर्तते सूत्रे। तो खट्त्रिंशत् तत्त्वात्मकं यत् प्रपञ्चं वर्तते तत् शिवस्य शिवदृष्ट्या तत् शिवस्य विग्रह वर्तते। मूर्तिमान कलेहर यथा लोकेपि जनाः दृश्यन्ते तो तद्वत् शिवः कश्चित् रूपः पंचमुखः दशबाहुः त्रिनेत्रः इत्यादि आकृतिः दार्शनिकैः न स्वीक्रियते। शिवः नाम खट्त्रिंशत् तत्त्वात्मकः विग्रहः। वस्तुतिथ्या हि सर्वतत्त्वविग्रहो वक्ष्यमाणनीत्या शिवः कथं भवति तद् अग्रे वक्ष्यति। ससंसारार्थं मया शक्तिकृतैक्याख्यात्या आख्यात्या भावान स्थान आभासयति ईश्वर प्रतिविज्ञा प्रपंचित न्यायेन। ईश्वर प्रतिविज्ञायाम् एवं प्रतिपादितं यद् स तु शिवः संसारार्थं संसरणार्थं माया शक्तिकृतैक्याख्यया मायया संयुक्तः। माया शक्तिः यत्र विमर्श शक्ति इत्यस्य पर्यायः। भावान अनात्मस्थान आभासयति। शैवदर्शनरीत्या यथा अस्मदादं सामान्य चैतन्यं भवति विशेषः चैतन्यं भवति अंतःकरण अवच्छिन्नेन चैतन्येन यद् भास्यते अंतःकरण अनवच्छिन्नेन चैतन्येन यद् अवभास्यते तत् उभयोः अवभासकत्वं शिवस्यैव आपाततः। येषां शैवदर्शनरीत्या स शिवः संसारार्थं सृष्ट्यादि जनकः भूत्वा मायाशक्तिकृत ऐक्याख्या मायाशक्त्या स मायाशक्तिकृत ऐकाख्यात्या भावान् वस्तुतः भावान् एक एव स मायाशक्त्या आत्मनः विस्तारार्थं स मायाशक्त्या अनात्मस्थान आभासयति। अनात्मस्थान अपि आभास अनात्मस्थानाम् अत्र शैवदर्शने विवर्तत्वं मिथ्यात्वं न भवति। येषां प्रकाशकत्वं परशिवस्यैव आपाततः भवति इति ईश्वर प्रतिविज्ञा प्रपञ्चितन्यायेन स शिवः कथं सर्वतत्त्वविग्रहः इति अत्रेण व्याख्यातम्। गुडपिण्डस्यैव मधुरतां यथा गुडपिण्डस्य इक्षुसारस्य विकाराणि भवन्ति गुडपिण्ड मधुरतां न मुञ्चन्ति। सर्वत्र माधुर्यं यावत् तु अनुगतं भवति तद्वत् शिवतत्त्वं शक्तितत्त्वम् आरभ्य पृथ्वीतत्त्वपर्यन्तं शिवस्य अनुगतिः सर्वत्र वरीवर्ते। शिवः अनात्मस्थान् अपि शिवव्यतिरिक्तान् अपि भावान् अवभासयति। ततस्तान् प्राणादीन् पुनः कांश्चित् लोकयात्रासु अस्मद्रूप प्रमात्रभेदेन स्थापयिष्यन् भिन्नीकृतानि प्रमेयानि तत्र पुनः कांश्चित् लोकयात्रासु अस्मत् रूप प्रमात्रभेदेन स्थापयिष्यन् भिन्नीकृतान् प्रमेयानि घटपटादिवैलक्षण्येन आत्मा भेदेन पश्यन् समाविशति इति उच्यते।
तो अस्मद्रूपसमाविष्टः इत्यस्मिन् समावेश इति पदस्य को अर्थः इति व्याख्यायते। ततस्तान् तान् तान् भावान् प्राणादीन् पुनः काश्चित् लोकयात्रासु, लोकयात्रा नाम लोकान् तत्सृष्ट्वा तदेव अनुप्राविश इत्यादि रीत्या ये लोकान् त्वात्मकं लोकं विरचय्य तस्मिन् तस्मिन् प्रविष्टाः और तस्मिन् तदनुरूप ग्राह्य ग्राहक भेदान प्रमात्र प्रमात्रादि भेदान आसाद्य शिवः यथा लोकयात्रासु अस्मद्रूप प्रमात्र भेदेन स्थापयिष्यन् भिन्नीकृतान् प्रमेयान् घटपटादीन वैलक्षण्येन आत्मा भेदेन पश्यन् समाविशति इति उच्यते। स्पष्टं न वा? वैलक्षण्येन वैलक्षेण अनात्म भेदेन पश्यन् समाविशति। आदौ स्वात्मा भिन्नान् प्रमेयान् निर्माति, लोकयात्रासु तेषु तादात्म्यम् आपन्नः तेषु प्रमात्र भेदेन स्थापयिष्यन् भिन्नीकृतान् प्रमेयान् घटपटादीन् वैलक्षण्येन आत्मा भेदेन पश्यन् स समाविशति इत्युच्यते। यदानीं शिवः अहमेवेदं सर्वम् इत्यादि आकारकः इत्यादि इत्यादि स्वात्मानं भावयति। अहमेव शिवादि पृथ्वी धरण्यन्तं प्रपञ्चम् अहमेव खलु इति यदानीं स्वात्मानं प्रत्यभिजानाति शिवः, तदानीं तस्य स समाविष्टः इति उच्यते। अस्मद्रूपसमाविष्टः इत्यस्मिन् समावेशपदस्य व्याख्या वर्तते। यावत्याच मात्रया समावेशस्तावन् तावन्मात्र सिद्धि संभवः। प्रथमस्तावत् कर्तृतानुसारी ज्ञानक्रिया योगः। तो अस्य समावेशः यावत्या च मात्रया समावेशः तावत् मात्र सिद्धि संभवः। ये समावेशः संपूर्णं न भवति, किंचित यावत् मात्रं समावेश नानात्वम् आसाद्य व्यवहार सिद्ध्यर्थं क्वचित् प्रमात्र भेदः क्वचित् प्रमेय भेदः इति मात्रया समावेशः, यावत् मात्रया क्वचित् न्यूनं समावेशः क्वचित् अतिरिक्तं समावेशः क्वचित् एवं मात्रा समावेशः मात्रा प्रमात्र प्रमेय तारतम्येनैव भवति। तावत् मात्र सिद्धि संभवः। प्रथमस्तावत् प्रथमः कर्तृतानुसारी ज्ञानक्रिया योगः। समावेशः कर्तृतानुसारी भवति। स्पन्दशास्त्रे यद् लिखितं महीच्छादनोदनं तस्य प्रेरकत्वेन वर्तते अपि तु आत्मबलस्पर्शात् पुरुषस्तत्समो भवेत् इति। तथा अन्यत्रोक्तम् ऐश्वरी प्रवृत्तिः अनयैव दृष्ट्या तत्तद् यर्थम् अधिकतरः तत्तद् हि अर्थम् अधिकतरः समावेशो अभ्यसनीयः स्वप्रयत्नेन अपि इत्येतपि सूच्यते। तो स्वप्रयत्नेन शिवस्य समावेशः उभयोः शिवस्य समावेशः कीदृशः अभ्यसनीयः स्वप्रयत्नेन अपि एवं तत्तद्धर्मी अधिकतरः। क्वचित् यदानीं मात्रया समावेशः अधिकं भवति क्वचित् न्यूनं भवति, तो एवं अधिकतरः समावेशः स्वयं शिवस्य स्वप्रकाशात्मकस्य शिवस्य एव समावेशः अधिकतरः भवति। तदेव स्वप्रयत्नेन अभ्यसनीयः। समाविष्टस्य शिवोऽपि इत्युच्यते देवदत्तादिरपि उभयोरैक्यगमना विशेषात्। भवान् अपि समाविष्टः शिवेन, अन्यः अपि शिवेन समाविष्टः, स्वयं शिवः अपि समाविष्टः स्वविमर्शशक्त्या ज्ञानेच्छा क्रियाद्या। शिवः अपि समाविष्टः, देवदत्तः अपि समाविष्टः, किन्तु ये देवदत्तादि अवच्छिन्नः समावेशः न अभ्यसनीयः, किन्तु शिवात्मिक शिवः यदा यादृशः समाविष्टः तत्र अभ्यासदशायां शिवः यादृशः समाविष्टः तस्यैव अभ्यासः करणीयम् इति यत्र उत्पलाचार्यस्य मन्तव्यम्। स तथाविधः शिवस्तथात्मने। एतावता स्पष्टं जातम्। नमः। अस्मद्रूप समाविष्टः। अस्मद्रूप इत्यस्य को अर्थः? समावेशः इत्यस्य समावेशः परिभाषितः।
स्वात्मनात्मनिवारणे ये पश्चात् अस्य विवेचनं क्रियते। समाविष्टस्य शिव स तथाविधः शिवः ततात्मने। तथाविधः नाम यत्र अधिकतरः समावेशः अधिकतमः समावेशः स तादृशः समाविष्टः शिवः तथाविधः शिवः ततात्मने। ततात्मने परापर रूप भगवत् सदाशिवादि प्रसरण मुखेन अनंत विस्ताराय निजस्वरूपाय परमशिव संज्ञाय नमस्करोतु। तादृशाय पराशक्ति तथाविध शिवात्मने नमः शक्त्या ततात्मने। ततः नाम ततस्तु नाम व्याप्त्यर्थं वर्तते, किंतु अत्र अविनाभाव प्रसंगे ततः स तथाविधः शिवः ततात्मने परापर रूप भगवत् सदाशिवादि प्रसरण मुखेन अनंत विस्ताराय। शिवः केवलम अनंत विस्तारः नाम ये हंता अनंत स्फुरत्ता जयति जगति सा शांकरी स्पंद शक्ति। शांकरी स्पंद शक्ति ये अनंत स्फुरत्तावती वर्तते। ये केवलम खट्त्रिंशत् तत्व परिमिता यद्वा केवलम चतुर्विंशति द्विशताधिक चतुर्विंशति भुवन परिमिता नास्ति, किंतु अस्य प्रमात्र प्रमाण प्रमेय भेदेन अनंत विस्तारः भवति। तादृशाय निजस्वरूपाय परमशिव संज्ञाय नमस्करोतु। यद्वा नमस्कुर्मः इत्यपि कदाचित् भवति। नमस्करोतु लडर्थे लोट निमंत्रणादो नमस्ते अस्तु इतिवत्। वयं शिवात्मानः परमेश्वराय नमस्करवाम इत्यर्थः। लोडर्थे वयं नमस्कुर्वामः, सर्वे वयं नमस्कुर्वामः। ये बहुवचनं तु यथा अन्यत्र भवति शिष्यादि विपेक्षया तथैव इहापि ऊहनीयम्। परत्वेन परमपुरुष प्रयोगो अकिंचित् रूपेण कृत्रिमहं भावस्य कर्तृतामात्रं तत्त्वमिति दर्शनार्थम्। कर्तृता केवलं अहंकारस्य भवति। परमशिवे नन्त्रनम्य भावः न भवति। परमेश्वरे उत्कृष्टत्वापकृष्टत्व तारतम्यः न भवति। अतएव ये परत्वेन यः प्रथमपुरुष प्रयोगः अकिंचित् रूपेण अकिंचित् रूपत्वेन कृत्रिमहं भावस्य कर्तृतामात्रं तत्त्वम् इति दर्शनार्थः। सर्वं च शिवमयम् इति नमस्कारे वाङ्मनसादि करणमपि शिव एव। यदि नमस्कारः क्रियते, नमस्क्रिया नाम प्रवीभावः। णुस्तवने नमः इति णुस्तवने णुं स्तवने णु प्रवीभावः। प्रवीभावः यत् प्रवीभावेपि स्तवनेपि उत्कृष्टत्वापकृष्टत्व तारतम्यः स्वीकार्यः तत् शिवे न भवति। यतोहि शिरः वाङ् मनसादिभिः करणमपि शिव एव। तदाह स्वात्मना इति। स्वात्मनात्मनिवारणे इत्यस्य व्याख्या क्रियते। तदाह स्वात्मना इति। स्वयं स्वात्मानम् अहो अहं क्व वर्तते, अष्टावक्रगीतासु वर्तते। अहो अहं नमो मह्यं यस्य मे नास्ति किंचन अथवा यस्य मे सर्वं यत्किंचित् सचराचरम्। तद्वदिहापि परमशिवस्य सर्वात्मकत्वे सति नमस्क्रियायाः अनुपपत्तिः। तत्र नमस्क्रिया करणादि वाङ्मनसादि करणानामपि शिवत्वे सति कः कं नमस्कुर्यात्। एवं सति स्वात्मना विघ्नापि तदात्मान एव निवार्य। शिवदृष्टि सर्वदा ईश्वराद्वैत शिवाद्वैत परको यं ग्रन्थः। अत्र तदेव मनसि निधाय मंगलाचरणं क्रियते। प्रारीप्सितस्य ग्रन्थस्य प्रत्यूह प्रशमनार्थं सर्वत्र गणपत्यादि विघ्न हरानां स्तवनं प्रसिद्धं ग्रन्थान्तरेषु। किन्तु अस्मिन् ग्रन्थे भगवता स्वयं शिवस्य सर्वात्मकत्वस्य अभ्युपगतिरेव विघ्नानाम् उत्सादनं। यतोहि विघ्नं हि नाम भिन्न विद्यत्व प्रथायाः प्रसरः विघ्नं भवति। शिव व्यतिरिक्तं यः स्वात्मानं जानाति, यथा श्रीचक्रार्चनार्चनादि समये भवता
ताम्बूलादिभिः प्रमुदितमदनः सन् शिवोऽहम् इति भावयन्, प्रमुदितचित्तः शिवोऽहम् इति भावयन् श्रीचक्रार्चनं क्रियते। तो तत्रैव शिवत्वस्य स्वप्रकाशात्मकस्य परमेश्वरस्य स्वात्माभेदेन अभ्युपगति प्रत्यूहान् स्वप्रकाशात्मकस्य शिवस्य स्वात्माभेदेन प्रत्यूहापगम एव स्वात्माभेदेन अभ्युपगम एव विघ्नोत्सारणम्। अन्यत्र कल्पसूत्रेपि एवं लिखितं, विघ्न ललितोपास्तो विघ्न प्रत्यूह विघ्न प्रचय प्रशमनार्थं गाणनायकीं पद्धतिम् आश्रयेत्। किन्तु तत्र इत्यपि लिखितं केवलं विघ्नोत्सादनम् एव तावत् न करणीयं महर्निशः। यत् प्रसक्तम् अर्चना पूजा विमर्शादिकं तदेव करणीयं। तो तमेव अत्र इत्येव तत्र अनुद्यते अस्मिन् प्रसङ्गे, विघ्नापि तदात्मान एव निवार्याः। तस्मात् शब्दार्थ चिंतासु न सावर्था न या शिवा। सर्वत्र शिवत्व व्याप्ति ही अस्मदादिभिः अनुसन्धीयते। विघ्नानाम् अपि शिवत्वं, विघ्न निवारणाय शिवेन यत् रूपम् आसादितं तस्यापि शिवत्वं। तो एवं स्वयं तदाह आत्मनिवारणे तदात्मान एव निवार्याः, विघ्नापि तदात्मान एव निवार्याः। शिवे विघ्नेषु अपि भेदबुद्धिः न करणीयम् इति शैवानां मर्यादा। आर्षाणां पौराणिकानां तु विघ्नानि असुराः मन्यन्ते, किन्तु अत्र शैवशास्त्रेषु विघ्नान्यपि शिवरूपाणि एव। अतएव येषाम् उत्सादनाय किमपि पृथक् भेदाग्रहपूर्वकं विघ्नानाम् उत्सादनं न क्रियते, अपि तु विघ्नाः अपि तदात्मन एव निवार्याः, तदाह आत्मनात्मनिवारणे स्वात्मनात्मनिवारणे। स्पष्टम्? काचित् शङ्का तु नास्ति एतावता? नास्ति। नमस्कारे च अस्मदीये इच्छाशक्तिः शैवी इत्याह निजया शक्त्या। अत्र यतो हि शिवाद्वैतं विमृश्यते, आत्मनः शिवेन भेदः विमृश्यते, अतएव विघ्नापि तदात्मान एव तदाह आत्मनिवारणे नमस्कारे च अस्मदीय इच्छाशक्ति शैवी इत्याह निजया शक्त्या नमः शक्त्या ततात्मने। कया शक्त्या? इच्छाशक्त्या। कीदृश्या इच्छाशक्त्या? शैवी इच्छाशक्त्या। पुरा एकवारं प्रोक्तम् अनेन, न इच्छानोदनं तस्य प्रेरकत्वेन वर्तते, अपि तु आत्मसमावेशात् पुरुषस्तत्समः भवेत्। तो अत्र ये इच्छाशक्तिः अस्य नमस्कर्तुः नास्ति। इच्छाशक्तिः शिवसम्बन्धे तया शक्त्या ततः, अर्थात अनुस्यूतः। अत्र अनुस्यूतः व्याप्यव्यापकभावः अत्र न स्वीक्रियते, किन्तु ततः नाम अविनाभावभागिन्या स्वशक्त्या निजया शक्त्या शैवी शक्त्या इच्छादिशक्त्या ज्ञानेच्छा क्रियादिशक्त्या ततात्मने अविनाभावभूतः शक्त्या संयुक्तः तादृशाय शिवाय नमस्कुर्यात् नमस्कुर्मः इति वा अर्थः। अभी तो स्पंदे भी वर्तते। अस्मिन् स्पंदकारिकायाः बह्व्यः कारिकाः अपि उदाहृतानि सन्ति। तथापि तत्रापि वर्तते स्वशक्तिचक्र विभव प्रभवं शंकरं नुमः। स्वतः शिवस्य शिवे नन्त्रनम्य भावस्य अवसरः नास्ति। शिवस्य शक्ति एव स्वशक्तिचक्र विभव। यदानीं शिवः स्वशक्तिचक्र विभवः स्वशक्तिचक्रे यदानीम् अस्माकं मते श्रीचक्रे यावत्यः शक्तयः ता एव स्वशक्तिचक्र विभवः। बिंदुचक्रे यः परमेश्वरः आराध्यते स एव शक्तिचक्रस्थ शक्तिभ्यः ऐक्यम् आपन्नः उपास्योपासकभावः नन्त्रनम्यभावं स्वीकरोति। एवं विधः शिवः आराध्य नमस्कार्यः इति एतावता मङ्गलाचरणस्य प्रयोजनम्। शिवः करोतु सततं करोतु निजया नमः शक्त्या शिवात्मने। इति प्रथमस्य कारिकायाम् अस्य वृत्तिः अपि अतीव रमणीया वर्तते। चिदाकाशमये स्वांगे विश्वालेख्यविधायिने सर्वाद्भुतोद्भवभुवे नमस्ते विषमचक्षुषे। सर्वोद्भवभुवः
तस्मै नमस्ते चिदाकाशमये स्वांगे विलेख्या विश्वालेख्य विधायिने। ये विश्वालेख्य षट्त्रिंशत् तत्त्वात्मकस्य भूतभौतिकं वा प्रपंचम कथम विदधाति परशंभुः क्वच विदधाति किमिह किं कायः सकलु किमुपायः त्रिभुवनम् इत्यस्य संक्षेपेण एकस्मिन्नेव कारिकायां लिखितं विश्वालेख्य चिदाकाशमये स्वांगे। स्वकीये चिदाकाशमये अंगे विश्वालेख्य विश्वाकृतिं लेख्यं यतो हि स्फुरत्ता भवति चित् शक्ति स्वशक्तेः स्फार एव विश्वाद्याकारेण स्फुरति। तो अत्र इहापि स्फुरत्तावादः स्वीक्रियते। विश्वालेख्य विधायिने विश्वाकृतिः पंचभूतात्मकाः खट्त्रिंशत् तत्त्वात्मकाः शिवादि ब्रह्मादि स्तंभात्मकाः कालाग्न्यादि शिवात्मकः यः विश्वं तस्तत् क्व लिखितं स्वयं स्वस्मिन् तु न भवति। तो चिदाकाशमयी स्वांगे चिदाकाशस्थ शिवात् पृथक् नास्ति। तस्मिन् स्व अंगे अंगभूते चिदाकाशे विश्वालेख्यं विदधाति यः तादृशाय शिवाय सर्वाद्भुतोद्भव भुवे। ये अत्यन्तम् अद्भुतं भवति। चिदाकाशे स्वांगे यह विश्वालेख्यं विदधाति ये अतीव महच्चमत्कृति। विश्वालेख्ये स्वांगे यह विश्वालेखं संकल्पे नैव विश्वं विदधाति तादृशं सर्व अद्भुत उद्भव भुवे। क्वचित् तु शिवाः पृथिव्यादिक्रमेण मन्यते स एव तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः आकाशाद् वायुः वायोर अग्निः अग्नेरापः इत्यादि रीत्या परिणामः क्वचित् परिणामः स्वीक्रियते क्वचित् विवर्तः स्वीक्रियते क्वचित् विश्वस्य संकल्पः स भूरित्यग्रे व्याहरत क्वचित् शब्दात्मिका सृष्टिः क्वचित् अर्थात्मिका सृष्टिः क्वचित् उभयात्मिका सृष्टिः। किंतु परमेश्वरः कीदृशं विश्वं विदधाति सर्व अद्भुतोद्भुवे। स्वयं स्वस्मिन् कलयति धरणी मातरां धरणीम् आशिवान्तं जगत्यः। स्वस्मिन् स्वाद विश्वं ये मंगलाचरणे अस्माभिः यः प्रोक्तं तत् अयमेवाभिप्रायः। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं। निजान्तर्गतं नाम स्वांगे स्वस्मिन्नेव स्वस्मिन् कीदृशे चिदाकाशे। स्थूलाकाशे भी नहीं स्थूलाकाशस्य तु कार्यत्वं मन्यते सूक्ष्माकाशे भी नहीं तस्य अपञ्चीकृत पंचमहाभूतानां कार्य भूतात्मकं सूक्ष्माकाशः भवति। चित्ताकाशे भी नहीं शिवस्य चित्तादीनां तु शिवस्य संकोच एव तावत् स्यात् चित्तस्य स्वतः कस्मिंश्चित् आकाशान्तर्वर्तित्वम्। और एवं सति चिदाकाशे चित्ताकाशे भी नहीं चिदाकाशे परमाकाशे तु तादृशस्पन्दः न भवति स्वयं शिवः परमाकाश। एवं चिदाकाशे चिन्मये आकाशे स्वांगे स्वांगभूते यह विश्वालेख्यं विदधाति तत् अतीव अद्भुत भुवः। अद्भुत नाम ये अस्य सृष्टि प्रक्रिया अत्यधिकम् अद्भुतं वर्तते। विश्वालेख्य विधायिने सर्वाद्भुतोद्भव भुवे नमो विषम चक्षुषे। विषमत्वम् अत्र वैषम्यं नाम प्रमात्र प्रमेय व्यवहारः द्वैतपरकः प्रमात्र प्रमेय व्यवहारः लोचनद्वयेन सूच्यते। अत्र टीकायामपि कथयति यद्धि प्रमाणप्रमेयलक्षणं विश्वं तद्भेदाभासेन मिथ्या एव इति नेत्रद्वितयेन दूत्यते भगवता। प्रमाण सर्वत्र प्रमात्र प्रमाण प्रमेय लक्षणं विश्वं प्रमाणं प्रमेयापेक्षया प्रमाणं भवति। प्रमेय प्रमात्र प्रमेय प्रमाणापेक्षया प्रमेयं भवति। उभयोः अन्योन्याश्रयत्वं भवति। तो तद्भेदाभासेन मिथ्या एवति नेत्रद्वितयेन एवं सूच्यते। परमार्थतस्तु तद्वत्तायामपि स्वात्मस्फुरत्तामात्ररूपत्वात् अस्य विश्वस्य न कापि भेदकलङ्कदोषकल्पना इति तृतीयनेत्रेण द्योत्यते। भवतः परमेश्वरस्य विषमचक्षुष्टत्वम् अत्र एवं परिभाष्यते यत् नेत्रद्वयोः प्रमात्र प्रमाण प्रमेयलक्षणं विश्वं तत्तु भेदाग्रहात् भेदाभासेन मिथ्या एव। मिथ्यात्वम् अत्र इहापि मिथ्यात्वं स्वीक्रियते।
तो अस्य मिथ्या प्रमात्र प्रमाण व्यवहारस्य मिथ्याभूतस्य नेत्रद्वयोः नेत्राभ्याम येषाम् उपलब्धिर्भवति। तृतीयेन ज्ञानचक्षुषेण प्रमात्र प्रमाण व्यवहारयोः मिथ्यात्वं निश्चीयते। मिथ्यात्व निश्चये सति एव मिथ्यात्वम् उपगच्छति। मिथ्यात्वं नाम स्वप्रतीतिकालं सत्तया प्रतिभासमानत्वं। तो यावत् भगवतः परमेश्वरस्य नेत्रद्वयोः प्रमात्र प्रमेण लक्षणं यावद् भवति तावदेव मिथ्यात्वम्। उद्घटिते तृतीये नेत्रे न कापि भेदकलङ्कदोषकल्पना इति तृतीयनेत्रेण द्योत्यते। ये प्रायशः ये इमे सर्वे अस्माकं सर्वत्र शास्त्रविधासु व्युत्पन्नाः आसन्। वृत्तिकाराः उत्पलदेवाचार्याः। तो अत्र मिथ्यात्वम् अपि अनेन स्वीकृतं। परमेश्वरस्य मिथ्यात्वम् अपि प्रपञ्चस्य स्वीकृतं, परमेश्वरस्य मिथ्याप्रपञ्चभूतस्य अधिष्ठातृत्वम् अपि स्वीकृतं। और अत्र मिथ्यात्वनिवृत्तिः मिथ्यात्वज्ञानम् एव। मिथ्यात्वं नाम प्रमात्र प्रमेय प्रमाण प्रमेय लक्षणं विश्वं मिथ्या आत्मनः शिवत्व ज्ञानं विना भवति। आत्मनः शिवत्वज्ञानं यदानीं स्फुरति, यदानीं जायते, प्रत्यभिज्ञायते, तदानीम् अत्यमिथ्याभूतस्य प्रमाणप्रमेयलक्षणस्य विश्वस्य स्वयमेव निवृत्तिः भवति तृतीयनेत्रेण। तच्च भगवता एव अन्यस्य न तु भेदाधिष्ठातृत्वम्। यदि भेदाधिष्ठातृत्वं कश्चित् अन्यः स्यात् तस्य प्रमाणप्रमेये व्यवहारे नानात्वं भविष्यति। एवं सति प्रतिस्विकं प्रतिव्यक्तिः यद्वा ये भेद अन्यस्य परमेश्वर व्यतिरिक्तस्य भेदाधिष्ठानत्वं न भवति। परमेश्वर व्यतिरिक्तानां केवलं परमेश्वरस्य एव भेदस्य निवर्तकत्वं भवति। अतएव परमेश्वर एव विषमचक्षुः अर्थात त्रिनेत्रवान्। ततश्च तत्रैव नमस्कारो युक्तः अन्यत्र तु किं फलम् इति वाक्यार्थ समन्वय दीपिकायां निर्मितं। वाक्यार्थ समन्वय दीपिका इदानीं सम्यक् न संपूर्णं न प्राप्यते। स्वांगे विश्वालेख्य विधायिने इति यदुक्तं पूर्वगुरुणा निरुपादान संभारम् अभित्तावेव तन्वते जगच्चित्रं नमस्तस्मै कलाश्लाघ्याय शूलिने। ये शिवं परमेश्वरं स्तुवन् येषां पूर्वगुरवः ये येषामपि गुरवः सोमानन्दपादाः एव आसन्। ग्रन्थकर शिवदृष्टिकार शिवानन्द एव उत्पलाचार्यस्य गुरुः आसीत्। तदा वीरेण व्यासेनपि मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं संभव सर्वभूतानां ततो भवति भारत। यदि आगमिकत्वात् तांत्रिकत्वात् तंत्रेषु वीर इति पदं वीरः भट्टः इति पदं यदा भवतां कर्णाटकदेशेपि सर्वे भट्टराया इति पदेन सर्वे ब्राह्मणाः निर्दिश्यन्ते, तद्वत् इहापि येभ्यः भगवान् व्यासः वीर इति पदेन निर्दिष्टः। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं संभवः सर्वभूतानां ततो भवति भारत इति सर्वाद्भुत भुवोद्भवे ये सृष्टिरचनायाः अद्भुता रीतिः शैवशास्त्रेषु यत् व्याख्यायते तस्य अत्र वृत्तिकारेण उल्लेखः कृतम्। एतावता स्पष्टं। द्वितीया कारिका पठ्यताम्। आत्मैव सर्वभावेषु स्फुरन् निर्वृत्तचिद् विभुः अनिरुद्ध इच्छा प्रसरदृक्रियः शिवः। पुरा नमस्कार्यः शिवः नमस्कार्यः इति प्रोक्तं। किमर्थं नमस्कार्यम् इत्यपि प्रोक्तं। शिव एव किमर्थं नमस्कार्यः इत्यपि प्रोक्तं। कथं नमस्कार्यः इत्यपि प्रोक्तं। शिव प्रणत्व शिव अभ्युपगमौ स्वात्मा भेदेन शिवस्य प्रत्यभिज्ञायां ये प्रत्युहा तेषाम् उपशमनं कथं क्रियते इत्यपि कृतम्। और ग्रन्थस्य प्रारीप्सितस्य ग्रन्थस्य निष्प्रत्युः परिसमाप्त्यर्थं विघ्नानाम् अपसारणाय अपि अन्यत् पृथक् किमपि न कर्तव्यं। शिव एव स्वात्मा भेदेन अभ्युपगन्तव्यः प्रत्यभिज्ञेयः इत्यपि प्रोक्तम्। इदानीं समस्तशास्त्रार्थं संक्षेपेण संयुक्तिकं प्रतिजानीते। शिवदृष्टिशास्त्रे आसमन्तात् सप्तसु वाहनिकेषु यत्किमपि प्रोक्तं तत्सर्वं प्रथमे द्वितीयायां कारिकाय। प्रथमस्तु मङ्गलाचरण एव तावत्।
द्वितीय कारिकायां शिव आत्मैव सर्वभावेषु स्फुरन् निर्वृत्तचिद्विभुः अनिरुद्ध इच्छा प्रसरः प्रसरदृक्रियः शिवः। अस्य अन्वयः एवं भविष्यति कि शिवः प्रसरदृक्रियः शिवः अनिरुद्ध इच्छा प्रसरः निर्वृत्तचिद्विभुः सर्वभावेषु आत्मा एव स्फुरति। स्फुरन् नाम अत्र स्फुरन् अनिरुद्ध इच्छा प्रसरः अयं श्लोके नमस्कारेक परमार्थोऽपि प्रयुक्त इहोदाहरणेन एव मन्तव्यः गमनभोजानिका इति तेन अभ्यवहार्य सर्वभावेषु स्वात्मैव शिव इति व्यवहर्तव्यम् इति प्रतिज्ञा। शिवस्य सर्वात्मभावः सर्वं शिवे वर्तते, शिवे सर्वं, यस्मिन् सर्वं, यतः सर्वं, यः सर्वं, सर्वतश्च यः, यश्च सर्वमयः नित्यं तस्मै सर्वात्मने नमः। एवं शिवस्य सर्वात्मकत्वम् एव परमेश्वरस्य अत्र अभिप्रेतं वर्तते। सर्वभावेषु स्वात्मा एव शिव इति व्यवहर्तव्यम् इति प्रतिज्ञा। निर्वृत्त चिद इत्यादि विशेषण कलापो हेतुः अत्र केचन एवं प्रत्यवस्थिताः सन्ति यत् परमार्थतः शिवस्य सर्वात्मभावः मन्तव्यः, लोकव्यवहारे तु भेदः वर्तते, लोकेऽपि कश्चित् शिव तो अत्र शिवत्वं लोकव्यवहारेऽपि प्रमात्र प्रमेय प्रमाण व्यवहारेऽपि प्रसृतेषु व्यवहारेऽपि शिवत्वम् एव सर्वं शिवम् इत्येव व्यवहर्तव्यम् इति येषाम् आज्ञा गुरूणां यथा आज्ञा भवति आदेशः तद्वद् येषां सर्वत्र सर्वं शिवमयम् एव ज्ञातव्यम्। निर्वृत्त चिद इत्यादि विशेषण कलापो हेतुः प्रतिज्ञा शिवस्य सर्वात्मभावः हेतुः निर्वृत्त चिद इत्यादि विशेषण कलापो कथम यतो हि पूर्णत्वात् निर्वृत्त चित् नाम चिन्मात्रत्वं पूर्णत्वम् इत्यादि विशेषण कलापो हेतु। यदि शिवे कस्मिंश्चित् विशिवे कस्मिंश्चित् अंशे यदि अशिवत्वं शिवव्यतिरिक्तत्वं कल्प्यते तर्हि निवृत्तिः न सिद्ध्यति, तर्हि चैतन्यात्मकत्वं न सिद्ध्यति। जप्तिमात्रे सति चिन्मात्रे सति चैत्याभावः अंजसैव सिद्ध्यति। तो शिवे असंपूर्णत्वं कस्मिंश्चित् एव देशे परिचिन्नत्वं जड़त्वादि व्यावर्तनाय जड़त्वादि व्यावर्तनेन जड़त्वादिकं मा प्रसज्येत इति कृत्वा सर्वभावेषु शिवस्य एव सर्वात्मत्वं स्वात्मत्वेन स्वात्माभेदेन शिव एव सर्वेषाम् आत्मा इति व्यवहर्तव्यम्। स्फुरन्निति धर्मिणो हेतुश्च स्वसंवेदन प्रत्यक्षं प्रमाणम्। कथं स्फुरन्यति शिवस्य सर्वात्मत्वे हेतुम् उक्त्वा स्फुरन्निति सर्वात्मभावेन स्फुरन् निर्वृत्तचित् विभुः तत्र स्फुरत्ता मात्रेण स्वसंवेदन प्रत्यक्षं प्रमाणम्। अत्र कश्चित् शिवः यदि भेदास्पदत्वेन इदङ्कारास्पदत्वेन यदि शिवः विवृश्यते तत्र स्वसंवेदनं न भविष्यति। असति संवेदने स्फुरत्ता न भविष्यति। स्फुरत्तायाः असति निर्वृत्तत्वम् और चिन्मात्रत्वं न भविष्यति। अतएव शिवस्य सर्वभावेषु स्वात्माभेदेन स्थितिः न सिद्ध्यति। अतएव स्फुरन् इत्यस्मिन् किं क्षत्रि प्रत्ययः वर्तते। अतएव स्फुरन् इति पृथक् पदम्। निर्वृत्तचित्वाद्येव च शिवत्वम् इति अर्थात् शिवलक्षणम् अपि दर्शितम्। तस्मिंश्च सिद्धे विषये शिवव्यवहारमात्रं तद्विषयं साध्यत ईश्वर प्रतिविज्ञोक्त क्रमेण। ईश्वर प्रतिविज्ञा क्रमेण शिवस्य सर्वात्मत्वम् अपि साध्ये एतावता तस्मिंश्च सिद्धे विषये शिवत्वव्यवहारमात्रं तद्विषयत्वं साध्यते ईश्वर प्रतिविज्ञा उक्त क्रमेण। यथा च चिन्निवृत्ति इच्छा ज्ञान क्रिया घटपट पर्यंत सर्वभावेषु भासमानेषु स्फुरन्ति तथा अग्रतो वक्ष्यते। एतावता शिव प्रतिविज्ञा उक्त क्रमेण शिवत्व व्यवहार शिवस्य एतावता साधितम्।
अब चिन्निवृत्ति इच्छा ज्ञान क्रिया घटपट पर्यंत सर्वभावेषु भासमानेषु स्फुरन्ति तथा अग्रे वक्ष्यति। यथा आत्मैव सर्वभावेषु सर्व इत्यस्मिन् शिवम् आरभ्य शिवस्य स्वसंविदाकारं शिवम् आरभ्य और घटादि पर्यन्तं सर्वत्र शिवत्वस्य शिवस्य सर्वात्मत्वं कथं भवति इति अग्रे इतः अग्रे वक्ष्यति। शक्ति शक्तिमतोरभेद इच्छा शक्तिमतश्चैक्यात् शक्तिपञ्चकं परापराद्यवस्थासु अवस्था व्यवहर्तु प्रमात्र्यपेक्षया इति ईश्वर पृथ्वीयोक्तनीत्या पुरस्ताद् वक्ष्यते। शक्ति शक्तिमतोर अभेद यदि तो स्पष्टम शक्ति पंचकम ज्ञानेच्छा क्रिया चित परादि शक्ति पंचकम येषां परा पराद्यवस्था परा अपरा चित्परा परात्परा इत्यादि पंचसु अवस्थासु व्यवहर्तु मात्र व्यवहर्तृमात्र अपेक्षया इति ईश्वर प्रतिव्योक्ति ये केवलम अस्य व्यवहाराय व्यवहार सिद्ध्यर्थम एव अस्य अपेक्षा भवति तदीश्वर प्रतिविज्ञायाम् अपि प्रोक्तम्। अनिरुद्ध इच्छा प्रसरः प्रसरद्विक्रियः शिवः। निर्वृत्ता वेद्य निराकांक्षा भवति। वेद्य निराकांक्षा वेद्य नाम प्रमेयमन्तरेण चैत्यं विना एव यः चिदात्मना अवस्थानं भवति तस्य निर्वृत्ति इति पदवाच्यम्। निर्वृत्त चिद विभु अनिरुद्ध इच्छा प्रसरः तो स्पष्टम। प्रसरक दृक्रिय शिव प्रसरत नाम देशिकवर्य कलिलावस्थायां देशिकवर्यस्य यावान् प्रसरः भवति कलिलावस्थायां विश्वोन्मेषदशायाम् अपि तावान् भवति। प्रसरत दृक्रिय शिव यथा दृक्रिया नाम दर्शनादिक्रिया तो दर्शन क्रिया कलिलावस्थायां इदानीं विश्वं कर्तुं प्रपञ्चं प्रमात्र प्रमेयादि लक्षणं प्रपञ्चं यदानीं कलिलावस्थायां बीजावस्थायां भवति तदानीं देशिकवर्यस्य परमेश्वरस्य दृष्टेः यादृशस्फारः भवति विश्वोन्मेषदिशायां यदानीं सम्पूर्णं विश्वं सृष्टं प्रसरति च निरन्तरं प्रसरति तस्मिन् दशायामपि देशिकवर्यस्य शिवस्थानीयस्य परमेश्वरस्य तावानेव भवति। अर्थात सृष्टि उन्मेष निमेष दशायाम् अपि शिवस्य दृशेः प्रसरः यथावत् भवति। अतरेव प्रसरत् इति पदस्य प्रयोगः। प्रसरत् दृक्रियः शिवः। तृतीयां स यदास्ते चिदाह्लाद मात्रानुभवत् तल्लयः। स यदास्ते चिदाह्लाद मात्रानुभवस्तल्लयः तदिच्छा तावती तावत् ज्ञानं तावत् क्रिया हि सा सुसूक्ष्म शक्तित्रितय सामरस्येन वर्तते चिदुरूपाह्लाद परमो निर्विभागः परस्तदा। स एव शिवः इत्थं भूतः शिवः सर्वं शिवरूपम् इति स्वसंवेदन सिद्धि व्यवहारमात्रं साध्यम् इति स्थितेः वाद्यन्तरं विमतिं निराकरिष्यन् परदशातः प्रभृति घटपटादिस्थितिपर्यन्तम् एवं रूपशिवता अवस्थिति सादृश्य प्रतिपादनं प्रस्तौति। एवं विधस्य शिवस्य ये अत्र केचन परिणाम सांख्य वैशेषिकादयः अत्र निरस्यन्ते। स्पष्टतया अग्रिमे पंचमे चतुर्थे पंचमे वा आहनिके येषां विधिवत् निराकरणं भवति। यः तु संक्षेप एव। स यदास्ते चिदाह्लाद मात्रानुभव तल्लयः स शिवः यदानीं चिदाह्लाद मात्र अनुभवः तल्लयः आस्ते तदिच्छा तावती ज्ञानं तावत् क्रिया हि सा। यदि ज्ञान क्रिया इच्छा इत्यादीनां तदानीं शोभा न भवति। इच्छा ज्ञान क्रिया आसां सामरस्यत्वेन वर्तते सुसूक्ष्म शक्ति तृतीय सामरस्येन वर्तते चिद्रूपा ह्लाद परमो निर्विभागः परस्तदा। परमेश्वरः यदानीं स्वमहिम्नि स्वसंविदाकारतया अवतिष्ठति तदानीं तस्य इच्छा ज्ञान क्रिया तावदेव भवन्ति। नाम तेन सर्वापि शक्तयः तस्य अविनाभावभूतया परया तादात्म्यमापन्नाः शिवेन अविनाभावतया अवतिष्ठन्ति। सुसूक्ष्मशक्तित्रय सामरस्येन वर्तते। सर्वापि शक्तयः सुसूक्ष्मं नाम सूक्ष्मं तु स्पष्टम् एव सूक्ष्म तेभ्यः अपि अन्तरङ्गाः तेभ्यः अपि सूक्ष्मतराः सुसूक्ष्म सामरस्येन वर्तते। सामरस्येन शिवेन ऐक्यभावः अविनाभावः
शिवा विना भावभूत एक स यदास्ति चिदाह्लाद मात्रानुभवतल्लयः तदिच्छा तावती ज्ञानम अजय अग्रे क्रियते यावन्नौन्मिषति तावदपि तावत्योक्त रूप शिवता तथा च शक्ति पंचकमपि तदानीम् एकरूपं व्यवहारापेक्षया कार्य समवाद अस्ति एव सा शक्त्याः अविनाभावदशामापन्नाः शक्त्याः शक्ति बहिरेव शक्ति नाम महेश्वर ये लिखति किं नाम महार्थमञ्जर्याम् एकस्मिन्नेव विभागे गजवृषयोः आकृतिविशेषे एकस्मिन्नेव वस्तुनि शिवशक्तिभेदविभागकल्पनां कुर्मः यदा कस्मिंश्चित् आलेख्यविभेगे आलेख्ये एक इतः अवलोक्य वृषभः प्रतीयते अन्यत्रस्मात् अन्य ततः अवलोक्य गजः प्रतीयते एकस्मिन्नेव आलेख्ये तदेव शिवयोः अविनाभावः भवति शिवयोः अविनाभावः एकस्मिन्नेव वस्तुनि भवति किन्तु इदानीं प्रसरोन्मेषदशायाम् अपि तादृशः एव और तस्य इदानीं शिवेन ऐक्यं शिवेन समरसीभूताः शिवेन अविनाभावभूताः तदानीमेव ऐक्यमेव भवति तदुक्तं चिदाह्लाद पूर्णचिदानन्दमात्रे अनुभवः प्रकाशनं न तु बाह्ये तत एव तत्रैव लयो यस्य स तथा चिल्लयः अनुभवति मात्रानुभवतल्लयः तदिच्छा तावती तावत् ज्ञानक्रिया हि सा तदानीं तस्य कश्चित् ज्ञानेच्छा क्रिया और चित्परा इत्यादीनां पृथक् कश्चित् विकासः पृथक् वैषम्यं न भवति वैषम्यं न भवति यावत् आसां शक्तीनां प्रसरः तावदेव परमेश्वरस्य प्रसरः यावत् परमेश्वरः तावदेव शक्तयः अपि भवन्ति न परं तदवस्थायां सुसूक्ष्म शक्ति तृतय सामरस्येन वर्तते चिद्रूपा आह्लाद परमो परमे निर्विभागा परस्तदा तदानीम् आसां कलिलावस्था इति किं महेश्वरानन्दनाथः अस्य कलिलावस्थायाम् इति उक्तवान् अस्य कलिलावस्थायां यादृशप्रसरः भवति तदानीं सुसूक्ष्मशक्तितृतय सामरस्य चिदुलूपा आह्लादपरमो निर्विभागा परस्तदा तदानीं निर्विभागा नाम सामरस्येन यथा माण्डुक्यकारिकायां वर्तते नानाजातीय तण्डुल घनपिष्टवत् आसं स्वजातीय विगत स्वगत विजातीय आदि भेदः तत्र आसां पंचशक्तीनां न विद्यते परमेश्वरेण सर्वदा एकीकारः भूत्वा तिष्ठत्यः न परं तदवस्थायाम् एतावता जातं स्पष्टं जातम् इयं पङ्क्ति कुत्र पठ्यते श्रीचरणः न परं तदवस्थायां व्यवस्थेषा व्यवस्थिता यावत् समग्र ज्ञानाग्र ज्ञातृस्पर्श दशास्वपि अच्छा अच्छा हाँ ठीक है न परं तदवस्थायां व्यवस्थेषा व्यवस्थिता यावत् समग्र ज्ञानाग्र ज्ञातृस्पर्श दशास्वपि स्थित्यते लक्ष्यते सा च तद्विश्रान्त्या यथावृत्तेन न भिन्न विषया प्रविभाग दशायां व्यभिचार इति भावः केवलं तदवस्थायाम् अन्यदशायाम् अपि सा तथा भूत ज्ञेयादि शून्य शुद्ध परिशिवा अवस्था अस्ति इत्याह तत् किं स्वशक्त्या ऐक्यमापन्नः शिवः प्रसरदरः दशासु किंचित् संकोचम् आपन्नः न इत्याह न परं तदवस्थायां व्यवस्थेषा व्यवस्थिता तदवस्थायाम् एषा भिन्ना व्यवस्था न भवति शिवस्य तावत् समग्र ज्ञानाग्रस्पर्शदशास्वपि स्थिता एव लक्ष्यते सा च स्थिति एव लक्ष्यते सा च तद्विश्रान्त्या तथा फले यथा विश्रान्ति अवस्थायां भवति तदैव समग्र ज्ञान ज्ञातृस्पर्श दशास्वपि शिवः भवत्येव तावती परावस्थायां क्रमाभावात् अभ्युपगम इच्छा प्रकाशो ज्ञानं संरब्धा क्रिया ये वृत्तिकारस्य अस्य विशद अस्य परिभाषा क्रियते परावस्थायां क्रमाभावः किंचित अभ्युपगमावस्थायां
स्थितैव लक्ष्यते सा च तद्विश्रान्त्या यथावर एवं न जातुचित् तस्य वियोगः त्रितयात्मना शक्त्या निर्वृत्तचित्तस्य तदभागविभागयो यदा तु तस्य चिद्धर्म विभवाय विभवामोदजृम्भया विचित्र रचना नाना कार्यसृष्टि प्रवर्तते भवत्युन्मुखिता चित्ता स्वेच्छाया प्रथमा त्रुटिः। परमेश्वरस्य शक्तिभ्यः जातुचित् कदानीमपि तृतयात्मना ज्ञानेच्छा क्रिया इत्यादिभिः वियोगः न भवति। स सदैव शक्तिभ्यः संपीदा पुरा अस्माभिः प्रोक्तं शिवयोः यः अविनाभावः तत्तु नित्यं वर्तते, प्रसरदशायाम् अपि वर्तते और संहारदशायाम् अपि वर्तते। यदा तु चिद्धर्माविर्भावा मोद विजृम्भया शक्त्या निर्वृत्तचित्तस्य स्थितैव अच्छा तस्य विचित्र रचना शक्त्या निर्वृत्तचित्तस्य तदभागविभागयोः तदा तु तस्य चिद्धर्म चिद् चिद् चिद्धर्म विभवामोदजृम्भया तस्य चिद्धर्मस्य यदा तु तस्य चिद्धर्मस्य विभवस्य आमोद अर्थात् आनन्दस्य जृम्भणं भवति तदानीमेव तस्य किंचित विभाग भेदादि प्रतीतिः भवति, किंतु वस्तुतः प्रतीतिः नास्ति। प्रसरदशायामपि शिवः सदैव शक्त्या संपृक्तः और सदैव चिद्धर्म विभवामोदजृम्भया सर्ग संहृतिकर्तारं प्रलयस्थितिकारकम् अनुग्रहकरं देवं वन्देऽहं भक्तवत्सलम् इति केनचित् जो श्लोकः उदाहरितं स्तुतिः। यदा तु तस्य चिद्धर्म विभव आमोदजृम्भया इदानीं तस्य शिवस्य विभागे यथाशक्तिपञ्चकस्थितिः तथा वक्तव्यं तत्क्रमेणाः पुरा प्रोक्तम् अविभागे तु प्रोक्तम् अविभागे शक्ति विना भावभूतः तिष्ठति, किन्तु इदानीं विभागे प्रसरदशायां शक्त्या यदि वियोगः भवति न वा भवति तच्च वक्तव्यं। तत्र विचित्र रचना नाना कार्यसृष्टिः प्रवर्तने प्रसरदशायाम् उन्मेषदशायां विचित्र रचना नाना कार्यसृष्टिः प्रवर्तने भवति उन्मुखिता चित्ता स्वेच्छाया प्रथमा त्रुटिः। यदा सो कामयत लोकानुसृजा इति ये एवं उपनिषद्वाक्येषु ये कामना आदि बीजं यथा भवता स्वलेखे विलिखितं ये प्रथमा यत् कामकलाया त्रुटिः भवति। त्रुटिः नाम अतीव कालस्य सूक्ष्मतरः एका त्रुटिः भवति। एक लव इत्यस्य निमेष इत्यस्य 50 किंचित अधिक 50 अधिकतमो 50तमो भागः त्रुटि इति नामधेय। विचित्र रचना नाना कार्यसृष्टि प्रवर्तने भवति उन्मुखिता चित्ता चित्तस्य औन्मुख्यं भवति तस्य रचनायां सा इच्छाया प्रथमा त्रुटिः। यतो सर्वस्य सृष्टिः परमेश्वरस्य संकल्पात्मिका सर्वेभ्यः मन्यते। स संकल्पः सर्वादौ कुतस्मात् उत्पन्नं कुतस्मात् जायते तस्मात् तस्य आमोदश्चमत्कारः। ये आमोदः आनंदेन देवस्यैष स्वभावोऽयम् आप्तकामस्य का स्पृहा। आप्तकामे स्पृहा न भवति, किन्तु देवस्यैष स्वभावः यथा स्वविभवं प्रकटीकर्तुं विख्यापयितुं सर्वत्र लोके ऐश्वर्यं दर्शयितुं भवति। भवताम् अत्र न श्रूयते, किं कुर्मः? अच्छा, किंचित अग्रे सरामः, पश्चात् वार्ता मनसि स्थापनीयं। भवता किं पृष्टव्यम् आसीत्? मनसि निधातव्यं। शक्तिकलापो सा त्रुटि इच्छाया त्रुटि यतो हि परमेश्वरः सर्वव्यापकः। परमेश्वरः सर्वभावेषु स्वात्मा आत्मत्वेन वर्तते। तस्य इच्छा अपि सर्वत्र सर्वभावेषु सर्वेषु स्वात्मा भेदेन वर्तते। सा इच्छा यतो हि सा इच्छा परमेश्वर अविनाभावभूता परमेश्वरी इच्छा सा सर्वत्र प्राणेषु अस्मदादिषु भवदादिषु तस्याः अनुगतिः दृश्यते। कथं दृश्यते? योगिभिः आगमिकाः सा इच्छाया प्रथमा त्रुटिः भवति उन्मुखिता चित्ता सा इच्छाया प्रथमा त्रुटिः। सा इच्छाया यया इच्छाशक्तिया परमेश्वरः ये विचित्र
रचनां निर्माति विश्वाकारेण तस्य स्फुरत्ता भवति, सा स्फुरत्ता सा इच्छाया त्रुटिः इदानीमपि अनुगता सर्वत्र दृश्यते। कथं दृश्यते? लोकव्यवहारेपि दृश्यते। एक विज्ञानभैरवे एकः अतीव उपयोगी श्लोकः वर्तते, तत् स्मरणीयं, मनसि स्थापनीयम्। योगिनां ये ग्राह्यग्राहकसंवित्तिः सामान्या सर्वदेहिनां, योगिनां तु विशेषोत्तर विषये सावधानता। ग्राह्यग्राहकसंवित्तिः प्रायशः जनाः सर्वे ग्राह्ये प्रसक्ताः भवन्ति, ग्राहकं कोऽपि न जानन्ति। अतएव ग्राहकज्ञानं विना यद् ग्राह्यं भवति तत्रैव सर्वो जनाः मोमुह्यमानाः। योगिनः अत्र अवहिताः भवन्ति। योगिनः आत्मनः सुप्रकाशात्मना शिवस्य साक्षित्वं, शिवस्य प्रमातृत्वं पुरस्कृत्य यत् तस्य सृष्टि ईश्वरी सृष्टिमेव प्रमेयत्वेन जानन्ति। अतएव एभ्यः योगिनामेव बोधगम्यः विषयः। लोके कथं दृश्यते? सा इच्छाया प्रथमा त्रुटिः, सा च दृश्या हृदुद्देशे कार्यस्मरणकालतः। कदाचित् अनवहिताः लोकयात्रासु टीवी इत्यादि दर्शने और कन्दुक क्रिकेट क्रीडा यद्वा हास परिहास आनंदोल्लासे सर्वं विस्मार्य जनः तिष्ठति। सहसा मया किं करणीयम् इति स्फुरति। सर्वदा विस्मारिते प्रपंच, सर्वदा विस्मृत्य अभिभूते सहसा मया इदानीं किं करणीयम् इति हृदये स्फुरति। कार्यस्मरणकालतः अहो मया इदानीं गन्तव्यं, समयः जातः। तत् कुतस्मात् ज्ञायते? तत् यतो हि सा इच्छाया प्रथमा त्रुटिः भवदादिषु अन्येषु रामरसलाई महोदयस्य हृदये और येषां दिवाकर दत्त महाभागानां हृदये, मम हृदये सा प्रथमा त्रुटिः सामान्यतया वर्तमाना। सा एव त्रुटिः, इच्छाया प्रथमा त्रुटिः, तत्र कार्यस्मरणकाले तस्य उद्रेकः भवति, सा दृश्या, तस्य उपलब्धिर्भवति। अनवैता ये नित्य अनवैता नित्य अन्यमनस्का भवन्ति, उक्तम् उपनिषत्सु समनस्काः सदा शुचिः। ये अमनस्काः भवन्ति तेषाम् अत्र व्यापारः नास्ति, ते तु नित्यते कार्यस्मरणकाले अपि तेषाम् इच्छाया त्रुटिः नोपलभ्यते। अत्र ये दीक्षितानां हृदये कार्यस्मरणकालतः इच्छाया त्रुटिः। द्वितीयः प्रहर्षावेदसमये, यदि अत्यधिके हर्षोल्लासे यदि कस्यचित् लाटरी आगच्छति, लाटरी यदि कश्चित् सहसा कोटिपतिः जातः, यदि कश्चित् जनाः अतीव प्रेष्टाः दीर्घकालं यावत् न मिलिताः, स सहसा पुरोवर्ती, तस्य सहसा कस्य प्रियस्य दर्शनादि समये सुतोत्पत्तौ कस्य पुत्रोत्पत्तिः भवति, तदानीं बहु हर्षः जायते। स कदाचित् नृत्यति गायति, तो तस्य आनन्दस्य संप्लवः कुतस्मात् भवति? यदि सा एव इच्छाया प्रथमा त्रुटिः, येन भगवान्, येन परमेश्वरः जगद्वैचित्र्यरचनां करोति, सा प्रथमा त्रुटिः अस्मदादीनां हृदयेऽपि वर्तमानाः, सा तदानीम् आविर्भवति, तस्याः दृश्यानां तस्य उपलब्धिर्भवति। दरदर्शनम् अतीव भीतः, यथा सहसा कति सर्पादिदर्शनं भवति, सहसा स्वप्नादि प्रत्यक्षे वा, तदानीं सम्पूर्णे शरीरे भय स्वेद रोमांच वैवर्ण्यं भवति, मूर्छा समायाति भिया। तो तस्मिन् अत्यधिके दरदर्शने भयसमये स भयः बुद्धिपूर्वकं न भवति, संकल्पपूर्वकम् अपि न भवति। स भयः तदानीं भयेन दरदर्शनेऽपि दरदर्शनं तर्ह्येव भवति, यतो हि सा इच्छायाः प्रथमा त्रुटिः अस्माकं सर्वत्र अनुगता वर्तते। प्रहर्षावेद समये दरदर्शने अनालोचतो दृष्टे विसर्ग प्रसरा। अनालोचते दृष्टे एकः दृष्टिर्भवति, अस्मिन् द्विधा वर्तते। एकस्तु सिद्धान्ततः इच्छाया प्रथमा त्रुटिः लोकव्यवहारे कथं दृष्टा, कथम् उपलभ्यते। द्वितीयः कथम् उपलभ्यते, यदि बुद्धिपूर्वकम् अत्र अवहितः तिष्ठेत् कश्चित् जनाः अत्यधिके भये दरदर्शने प्रहर्षावेद समये कार्यस्मरणकाले छिक्कादौ अपि विज्ञानभैरवादौ अस्य बहवः उपायाः सन्ति।
ते उपायेषु यदि कश्चित् अवहितः निष्ठितः स अस्याः इच्छायाः प्रथमा त्रुटिः उपलब्धुं शक्यते, तेन इच्छाया प्रथमा त्रुटिः अधिगन्तुं शक्यते। अनालोचनतो दृष्टे विसर्ग प्रसरास्पदे विसर्गोक्ति प्रसंगे च वाचने धावने तथा एक वाचने धावने यदानीं कश्चित् जनाः अत्यधिकाः उपद्रुताः धावमानाः ये कदाचित् वाचने एक द्रुतपाठे अपि भवति। कश्चित् पाठः यदि भवता भाष्यपाठं कृतं दुर्गासप्तशत्याः पाठं कृतं यद्वा कश्चित् पाठः महता जवेन द्रौत्येन दीर्घं यावत् भवति तदानीम् आवेशः जायते। मातृकानाम् आवेशः न भवति, तदानीम् आवेशः जायते। सा इच्छायाः प्रथमा त्रुटिः या परमेश्वरेण सृष्टिकाले या परमेश्वरे स्थिताः सा एव तस्य परमेश्वरस्य यत् सृष्टं तस्मिन्नपि अनुगताः, अस्मदादिषु अपि अनुगताः, किन्तु एतासु अवस्थासु सा त्रुटिः द्रष्टुं शक्यते। विसर्गोक्तिप्रसङ्गः स्त्रीप्रसङ्गे यदि बुद्धिपूर्वकं क्रियते, गृहस्थधर्मादौ अपि दृश्यते। एतेषु प्रसंगेषु सर्वशक्तिविलोलता, सर्वापि शक्तयः आदौ शक्तयः ज्ञानेच्छा क्रिया चित्त परा इत्यादयः शक्तयः या परमेश्वरेण पश्चात ये उच्छूनतां प्राप्ताः तत्तत् संसर्गेण परमेश्वरः पंचकृत्य विधायकत्वं भवति परमेश्वरस्य, सा एव सर्वापि शक्तिः एकलोलतां प्राप्ताः परमेश्वरेण ऐक्यं प्राप्ताः आसु दशासु उपलभ्यते। अतिक्रुद्धः प्रहृष्टो वा किं करोमि इति वा मृशन् धावन् वा यत्पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। अतिक्रुद्ध अतिक्रोधादि प्रसंगे ये अदीक्षिताः अत्यधिका क्रुद्धाः केचन नृत्यन्ति, केचन रुदन्ति, केचन हसन्ति, उन्मत्तवत् हसन्ति। अतिक्रुद्धाः किं करोति? किन्तु ये दीक्षिताः यः अत्र इदानीं यथा भवता ज्ञातं या इच्छाया प्रथमा त्रुटिः या अस्माभिः तदानीं सृष्टिकाले परमेश्वरस्य हृदये वर्तमाना सा इदानीं सदादीनां हृदयेऽपि वर्तते। अतिक्रुद्ध अवस्थायां सहसा सा त्रुटिः सर्वापि शक्तया एकलोलतां प्राप्तः परमेश्वरेण एकीभावं भजन्ति और तत्र भावः शिवात्मैक्य भावः आसु दशासु अपि आविर्भवति। कुत्सिते अकुत्सितस्य स्यात् कथम् अनुगताति चेत् स्वरूप प्रसार रसतो गरितत्वम् अयुक्तिमत् पंच प्रकार कृत्योक्ति शिवत्वात् निजकर्मणे प्रवृत्तस्य निमित्तानाम् अपरेषां कमार्गणम्। अपेषु कुत्सिते के काचन ये इच्छाया प्रथमा त्रुटिः कुत्सिते व्यवहारे दृश्यते, अकुत्सिते व्यवहारे भी दृश्यते, किंतु कुत्सिते अकुत्सिते व्यवहारे येषाम् अकुत्सिते येषां कथम् उन्मुखता कथं भवति? औन्मुख्यं शिवस्य औन्मुख्यत्वं रूपप्रसाररसतः गर्हितत्वम् अयुक्तिमत् कस्यापि, यतो हि ये सर्वं शिवस्यैव प्रसरः अतः क्वापि गर्हितत्वं न भवति। तस्मात् शब्दार्थचिन्तासु न सा अवस्था न या शिव। शिवव्यतिरिक्ता गर्हिता कापि अवस्था न भवति। गर्हितत्वम् अयुक्तिमत् पंचप्रकार प्रकृत्योक्तिः पंचप्रकार प्रकृत्योक्तिः पंचप्रकार प्रकृतियोक्तिः शिवत्वात् निजकर्मणे प्रवृत्तस्य निमित्तानाम् अपरेषां कौमारगणम्। स्वयं शिवः कदाचित् सृजति स एव शिवः, पालयति स एव शिवः, संहरति स एव शिवः, निगृह्णाति स एव शिवः अनुगृह्णाति। अतएव शिवदृष्ट्या क्वचिदपि गर्हितत्वं कुत्सितत्वम् अकुत्सितत्वं नास्ति। तो शिवत्वस्य औन्मुख्ये या काचन प्रक्रियाः सन्ति, इमा प्रक्रियापि न सन्ति, उपायापि न सन्ति। ये केवलम् इच्छाया प्रथमा त्रुटिः लोके कथं विद्यते, लोकव्यवहारे कथं अनुमातुं यद्वास्य अनुभवः कथं भवति तस्य तत्र उल्लेखः वर्तते। अत्र कुत्सितम् अकुत्सितत्वं यद्वा गर्हितत्वम् अगर्हितत्वम् ईदृशी कल्पना शैवशास्त्रिणः न स्वीकुर्वन्ति। ये किंचित द्वित्राः ईदृश्य बहवः उपायाः सन्ति येन इच्छायाः त्रुटिः स्वशरीरे अभ्यन्तरे क्षुधादि प्रसंगे यदानीं छिक्का भवति
यदानीं या काचिदपि इच्छा मनसि समायाति तां न्यकुर्यात्। महिम्नि अवस्था ये भवति, बहवः उपायाः सन्ति। येषु कमपि उपायम् आश्रित्य इच्छाया प्रथमा त्रुटिः इदानीमपि सर्वेभ्यः अधिगन्तुं शक्यते और तेनैव इच्छाया तेनैव ईश्वरस्य परमेश्वरस्य औन्मुख्यं भवति इति व्यवहारेपि सर्वथा वर्तमानोऽपि संयोगीमयि वर्तते। अत्र केवलम् अवधानपूर्वकं स्थेयम्। ये प्रकरणम् अत्र समाप्यते। बोधस्य प्रवृत्तस्य निमित्तानाम् अपरेषां क्वमार्गणं गच्छतो निस्तरङ्गस्य जलस्य अतितरङ्गिताम्। आरम्भे दृष्टिमापात्य तदोन्मुख्यं हि गम्यते। व्रजते मुष्टितां पाणेः पूर्वः कम्पस्तदेक्षणे बोधस्य स्वात्मनिष्ठस्य रचनां प्रतिनिवृत्तिः तस्याः तदास्था प्रविकासो यः तदोन्मुख्यं प्रचक्षते। यद् औन्मुख्यं भवता प्रोक्तम् आरंभे दृष्टि यद् औन्मुख्यं प्रोक्तम्, औन्मुख्यम् इत्यस्य को अर्थः कथं परिभाष्यते? अग्रे औन्मुख्यं ये विशदं करोति। गच्छतो निस्तरङ्गस्य जलस्य अतितरङ्गितां। निस्तरङ्गः जलः यदानीं गच्छति प्रवहति तडागे सरोवरादौ जलाशयादौ जलं निस्तरङ्गं भवति। तस्यैव जलस्य यदि गच्छतः प्रवहतः तरङ्गिता भवति। तस्मिन् स्पन्दः जायते, तरङ्गाणि उद्भवन्ति। आरम्भे दृष्टिमापाद्य तदौन्मुख्यं हि गम्यते। तो यदि तस्य तरङ्गादीन् निरस्य कुतः आरब्धं जलं, कुतस्मात् आरब्धं, तस्य औन्मुख्यं गम्यते। तरङ्गादौ गच्छतः जलस्य निस्तरङ्गभावं यदानीं विवृश्यते तस्यैव औन्मुख्यम् इति संज्ञा भवति। व्रजतो मुष्टितां पाणेः पूर्वः कम्पस्तदेक्षते। बोधस्य स्वात्मनिष्ठस्य रचनां प्रति निर्वृतिः तदास्था प्रविकासो यस्तदौन्मुख्यं प्रचक्षते। यथा कश्चित् जनः गच्छति, जवेन गच्छति, तत्र अभ्यासवशात् तस्य मुष्टिः निबध्यते, मुष्टिं निबध्य गच्छते। तो मुष्टितां पाणे तिष्ठतः पाणिः स्थिरं भवति। यदानीं गच्छति सर्वादौ करे गतिः भवति। यदानीम् आसीनः उत्तिष्ठति सर्वादौ हस्ते कम्पनं भवति। बोधस्य स्वात्मनिष्ठस्य रचनां प्रति निर्वृतिः तदास्था प्रविकासो यस्तदौन्मुख्यं प्रचक्षते। किं नाम औन्मुख्यम् इत्यत्र यतस्य क्रिया जलस्य, स्थिरस्य जलस्य तरङ्गिताद्यादीनि व्यावृत्य यदानीं जलं स्थिरम् आसीत् तदानीं तस्य दृष्टिम् तदानीं तस्य आरम्भस्य विमर्शः, आरम्भे दृष्टिं दत्वा औन्मुख्यं भवति। तदेव गच्छतः अपि बोधस्य स्वात्मनिष्ठस्य रचनां प्रति निर्वृतिः। स्वात्मनिष्ठस्य बोधस्य यदानीं तद्वदेव क्रिया भवति, स्फुरत्ता भवति। सुसंविदाकारतया अवस्थितस्य परमेश्वरस्य यदानीं ज्ञानेच्छा क्रिया चित्परादि शक्तीनां संयोगेन नानाविध सृष्टिरचना भवति। तदानीं सृष्टिरचनां तस्य स्पन्दनं तस्य स्फुरत्ताम् उपेक्ष्य स्वसंविदाकारतया यदा अवस्थितः तस्य अवलोकनं नाम औन्मुख्यम्। एतावता औन्मुख्यं परिभाषितम्। बोधस्य स्वात्मनिष्ठस्य रचनां प्रति निर्वृतिः तदास्था प्रविकासो यस्तदास्था तस्मिन् यः अवस्थितिः तस्य प्रविकाशः औन्मुख्यं प्रचक्षते। अलम् अद्य तावत्। ओम इतः शब्दः न श्रूयते। गुरु जगदिदं प्राङ्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्भते योगी वयस्वेच्छया मायावीव विजृम्भते विजृम्भयत्यपि स्वेच्छया तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। ओम।